तुम देहत्रयातीतः तुम कालत्रयातीतः तुम मूलाधारी पुरोहित सर्वसर्वज्ञ महातां गुरुधारी नित्यं तुम ब्रह्मा सर्वविश्व तुम रुद्राक्ष तुम इंद्राक्ष तुम अग्नि तुम वायु तुम सूर्य तुम चंद्रमा तुम ब्रह्मभूरादि भूरादि भूरादि तदनन्तरम् अनुसारपतनाधेतुवशतं तारेण रुद्रमे वितत्योऽस्यरूपकारः ब्रह्ममहारूपं रूपं बिन्दुरुद्रोगुणाः ध्यायन्ति नित्यं योगी योगिनां ब्रह्महानुनाथपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेषु नमोदराय एकदन्ताय विघ्नासने शिवसुताय श्रीभरतोदये नमो नमः हरि ओं महङ्गं हरे पुलकभूषणमाश्रयन्ति रङ्गाङ्गने वमुकुलं भरणं तमालं हरिः ओं ॐ गणानां गणपतिं हवामहे प्रियानन्दा प्रियपतिं हवामहे निधिनान्दानिधिपतिं हवामहे वसुममाहं जाने गणनाथं जाति मा गायत्री त्रिशूलगणपञ्चाशः दिहदुसिंह ककुसुमदेभिः संयन्त्रवादिपदा जात्यनुपदा त्रिपदा जात्यगणपदाः मिश्राराजगन्धाः सूचिभिः संयन्त्रवासः सोमाः सह चन्द्रसावृतः सह प्रमारिग्रहः शतदैत्याः पूर्वे कां बन्धाम् अनुदिशरीरः अनाये नरसिंहाजागृतौ दूरमुनैति देवं दूरमुनैति मनः शिवसङ्कल्पमस्तु येन कराण्यपरोमणि चक्षुवन्तः प्रजान तन्मे मनः शिवसङ्कल्पमस्तु व्रतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यदग्नियनोपदेन सर्वं माधुर्यत सप्तभूताः नमे मनः शिवसङ्कल्पमस्तु सुमाचः सामययोगं जयसिं प्रतिसुजारतना भाविवाराः दशमिष्टकं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु शिवसङ्कल्पमस्तु हरि ओं महासहस्रशीर्षः गुरुभः सहस्राक्षः सहस्रपादा सहभूमिगुं सर्वकुसुमार्चितसागुरम्मा भूर्भुवस्सुरेन्द्रं सर्वं जगद्भूतं दशभाव्यं उदाविद्वसे सानोदरन्ते नातिर्भुवने तावानिशमहिमातो छायाश पुष्पुकः पादेश स्वाभूतानि त्रिपादशामृदन्ति वेदिकादुर्धौदैर्गुरुः पादोऽस्यः भवतु नः ततो विक्रमकामशासनान् सरे अभीतसो विराजजायत विराजो अभिभूरुभः स जातो अदर्चनमस्ताधूरिवतो पुनः तस्मात् सर्वभूतः संभृतं प्रगदा जन्मा पशुसाचकलेवाय व्यानारण्याभ्यासं तस्माद्या सर्वभूतनिचः सामान्यते छन्दागो सिजगिरे तस्मादथवायायन्तदेकेतो भयः गतः गावो हयगिरे तस्मादथवाजाता अजावयः जं बहिरूपं वरगञ्जातमगतः तेन देवा ऐदन्तसत्यारिवेशये तदरुहं तदभूगतिधामकलवन्नामुखं कुलस्यासि किं बाहुर्मूढो पादावचेतो ब्राह्मणो समखमाचेताहो राजन्यः पितः